ಗೋವಿಂದ संप्राप्ते सन्निहिते काले नहि नहि रक्षति दुःखं मूढजगीहितनागम कृष्णा कुरु सद्बुद्धिं मनसि विकृष्णा यल्लभसे निजकर्मोपातं वित्तं तेन विनोदय चित्तम् नारीस्तनभरणाभिवेशं दृष्ट्वा मादामोहावेशम् एतन्मांसवसादिविकारं मनसि विचिन्तय वारं वारम् नलिनीगलगतजलमतितरलं तद्वज्जीवितमतिशयचपलम् दिव्याघ्रविमानग्रस्तं लोकं शोकहतं च समस्तम् तावद्वित्तोपार्जनसक्तः निजपरिवारो रक्तः पश्चाज्जीवति जर्जरदेहे वातां कोऽपि न पृच्छति गेहे यावत्पवनो निवसति देहे तावत् पृच्छति कुशलं गेहे गतवति वायो देहाकाये भार्या बिभ्यति तस्मिन् काये बालस्तावत् क्रीडासक्तः तरुणस्तावत् तरुणीसक्तः वृद्धस्तावत् चिन्तासक्तः परे ब्रह्मणि कोऽपि न सक्तः कालेकान्ताकस्ते पुत्रः संसारोऽयमतीव विचित्रः तस्य त्वं कुत आयातः तत्त्वं चिन्तय तदिह भ्रातः सत्सङ्गत्वे निस्सङ्गत्वं निस्सङ्गत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलितत्वं निश्चलितत्वे जीवन्मुक्तिः वैशिगते तत्कामविकारः शुष्के नीरे तत्कासारः क्षीणे वित्ते कः परिवारः ज्ञाते तत्त्वे कः संसारः मा कुरु धनजनयौवनगर्वं हरिनिमेषात् कालः सर्वम् मायामयमिदमखिलं धित्वा ब्रह्मपदं त्वं प्रविश विदित्वा विनयामित्यौ सायं प्रातः शिशिरवसन्तौ पुनरायातः कालक्रीडति गच्छत्यायुः तदपि न मुञ्चत्याशावायुः कान्तार्धनगतचिन्ता
पश्यन्नपि च न पश्यति मूढः उदरनिमित्तं बहुकृतवेषः अन्तं गलितं फलितं मुण्डं दशनविहीनं जातं तुण्डम् वृद्धो याति गृहीत्वा दण्डम् तदपि न मुञ्चत्याशापिण्डम् अग्नेवं निपृष्टे भानुः रात्रौ शुभुकसमर्पितजानुः करतलभिक्षस्तरुतलवासः तदपि न मुञ्चत्याशापाशः कुरुते गङ्गासागरगमनम् व्रतपरिपालनमथवा दानम् ज्ञानविहीनः सर्वमतेन भजति न मुक्तिं जन्मशतेन सुरमन्दिरतरुमूलनिवासः शय्याभूतलमजिनं वासः सर्वपरिग्रह भोगत्यागः तस्य सुखं न करोति विरागः योगरतो वा भोगरतो वा सङ्गरतो वा सङ्गविहीनः यस्य ब्रह्मणि रमते चित्तम् नन्दति नन्दति नन्दत्येव भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपियेन मुरारिसमर्चा क्रियते तस्य यमेन न चर्चा पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे बहुदुस्तारे कृपया पारे पाहि मुरारे प्रख्यातर्पटविरचितकण्ठः पुण्या पुण्यविवर्जितपन्थः योगी योगनियोजितचित्तः रमते बालोन्मत्तवदेव कस्त्वं कुत आयातः कामे जननी को मे घातः इति परिभावय सर्वमसारम् विश्वं त्यक्त्वा स्वप्नविचारम् त्रैको विष्णुः व्यर्थं कोप्यसि मय्यसहिष्णुः सर्वस्मिन्नपि पश्यात्मानम् सर्वत्रोऽस्मृतभेदज्ञानम् शत्रौ मित्रे पुत्रे बन्धौ मा कुरु यत्नं विग्रहसन्धौ समसमचित्तः सर्वत्र त्वम् वाञ्छस्य चिराद्यपि विष्णुत्वम् कामं क्रोधं लोभं मोहम् त्यक्त्वात्मानं भावय कोऽहम् आत्मज्ञानविहीना मूढाः ते पच्यन्ते नरकनिगूढाः ध्येयं गीता नाम सहस्रम् ध्येयं श्रीपतिरूपमजस्रम् ज्ञेयं सज्जनसङ्गे चित्तम् ध्येयं दीनजनाय च वित्तम् सुखदं क्रियते रामा भोग
शरणम् अर्थमनर्थं भावय नित्यम् नास्ति ततः सुखलेशः सत्यम् पुत्रादपि धनभाजां नीतिः सर्वत्रैषा विहिता रीतिः प्राणायामं प्रत्याहारम् नित्यानित्यविवेकविचारम् चाप्यसमेतसमाधिविधानम् पूर्ववधानम् गुरुचरणाम्बुजनिर्भरभक्तः संसारादितिराद्भवमुक्तः सेन्द्रियमानसनियमादेवम् द्रक्ष्यसि निजहृदयस्थं देवम् मूढः कश्चन वैयाकरणः श्रीमच्छङ्कर भगवच्छिष्यः बोधित आसीत् चोदितकर्णः बोधित आसीत् चोदितकर्णः बोधित आसीत् चोदितकर्णः इति श्रीमच्छङ्कराचार्य विरचितम् मोहमुद्गरः सम्पूर्णम्। हर नमः पार्वतीपतये हर नमः पार्वतीपतये हर नमः पार्वतीपतये इंदिरारमण गोविंद ओम भद्रं कर्णेभिः